पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजञ्च पवित्रां संस्कृतिं तथा संरक्षननु कुर्याम विश्वं शान्तिसमन्वितम्। नमस्सर्वेभ्यः, मम नाम सुमलता, कूपटिनो संस्कृतकेन्द्रस्य कार्यकर्त्री अस्मि। अस्माकं सौभाग्यं यत् श्रीमान् श्रीशवर्यः हिन्दूपरम्परामासस्य अङ्गत्वेन आयोजिते अस्मिन् कार्यक्रमे मुख्यवक्तृरूपेण उपस्थितः अस्ति इति। श्रीशवर्यः मूलतः भारते नागपुरतः, पञ्चचत्वारिंशत् पूर्वम् इञ्जिनीरिङ्ग् विषये स्नातकपदवीं प्राप्य राष्ट्रीयस्वयंसेवकसङ्घस्य प्रचारकः अभवत्। सङ्घे विविधानि दायित्वानि निरूढवान्। श्रीशवर्यः सङ्घस्य आदेशानुसारम् अष्टादशवर्षेभ्यः पूर्वं संस्कृतभारत्याः पूर्णकालिकः अभवत्। अधुना महोदयः भारते संस्कृतभारत्याः अखिलभारतीयसम्पर्कप्रमुखः अस्ति। अमेरिकादेशस्य राष्ट्रीयसमीक्षागोष्ठ्यां मार्गदर्शनं कर्तुम् आगतवन्तं श्रीशवर्यं हिन्दूपरम्परामासं निमित्तीकृत्य एष धर्मः सनातनः इत्येतं विषयं प्रतिपादयतु इति प्रार्थये। स्वागतं श्रीशमहोदय। नमस्ते। अद्य धर्मः इति विषयः प्रतिपादनीयः अस्ति। गीतायाः प्रथमः शब्दः अस्ति धर्मक्षेत्रे इति। अतः यः कोऽपि गीतां पठति सः अचम्भितः भवति। धर्मक्षेत्रस्य उपयोगः विशेषणरूपेण जातः अस्ति। किन्तु विशेषणं कस्य? तु कुरुक्षेत्रस्य। कुरुक्षेत्र नाम युद्धक्षेत्रम् इति सर्वे जानन्ति। अतः युद्धक्षेत्रस्य विशेषणं धर्मक्षेत्रं कथं वा भवितुमर्हति इति प्रथमवारमेव यः गीतां पठति तस्य मनसि प्रश्नः उदेति। तादृशः प्रश्नः रामायणे अपि भवति। यथा गीता इति महाभारतस्य अङ्गं, तथैव रामायणे अपि रामरावणयोः युद्धं धर्मयुद्धम् इति प्रसिद्धम् अस्ति। तु उभयत्रापि धर्माधर्मयोः युद्धम् इति प्रतिपादितं, मूलविषयः सः एव। अतः जनाः धर्मः इत्युक्ते किम् इति चिन्तयन्तः भवन्ति। अतः उभयत्रापि महाभारते रामायणे च धर्मः इत्युक्ते समाजनियमानां पालनं करणीयम् इति धर्मः। समाजनियमाः केन निर्मिताः? तु समाजधुरिणैः निर्मिताः। ते सामान्यतः ऋषयः भवन्ति स्म। पुराकाले राजानः
नियमानां निर्माणं न कुर्वन्ति स्म, ऋषयः कुर्वन्ति स्म। ऋषिभिः ये नियमाः निर्मिताः तेषाम् आधारेण समाजः चलेत् इति द्रष्टुं राजसत्ता भवति स्म। अतः राजा इति दण्डाधिकारी, सः यदि नियमानां पालनं न भवति तर्हि दण्डयति स्म। किन्तु राजा स्वयं नियमानां निर्माणं कर्तुम् अधिकृतः न भवति स्म। तादृशी व्यवस्था इतिहासकाले आसीत्। तस्मिन् काले समाजनियमेषु महिलानां विषये बहु स्पष्टनिर्देशः आसीत्। यः कोऽपि महिलानाम् उपरि अत्याचारं करोति, ये केऽपि विनयभङ्गं कुर्वन्ति, ये केऽपि अपहरणं कुर्वन्ति, तेभ्यः मृत्युदण्डः इति एव विषयः आसीत्। महाभारते तु कौरवैः बहु दोषाः आचरिताः आसन्। तेषु प्रमुखः दोषः आसीत् राजसभायां द्रौपद्याः वस्त्रहरणम् इति। अतः स्वगृहस्यैव स्नुषा सार्वजनिकरीत्या प्रताडिता, अत्याचारिता इति कारणेन युद्धं सञ्जातम्। तत्र ये महिलायाः पक्षे आसन् ते सर्वे धार्मिकाः, ये महिलायाः विरुद्धम् आसन् ते सर्वे अधार्मिकाः इति एव व्याख्या सरलतया कृता आसीत्। रामायणे अपि तथैव सीतायाः अपहरणं रावणेन कृतम् इति कारणेन रावणः अधर्मी, रामः धर्मी इति एव व्याख्या अस्ति। अतः उभयत्रापि समाजस्य नियमाः न पालिताः इति कारणेन ये पालनं न कृतवन्तः तेभ्यः मृत्युदण्डः एव दत्तः। साम्प्रतं समाजे चर्चा प्रचलति, मृत्युदण्डः अनिवार्यः अस्ति वा, जन्म आजन्मकारावासः इति न शक्यते किम्? किन्तु तादृशी चर्चा व्यर्था इति मम मतम्। रामायणकालतः दण्डः सुनिश्चितः अस्ति, सः मृत्युदण्डः। अतः प्रतिविजयादशमी दिने रावणदहनकार्यक्रमः उत्तरभारते भवति। एतत् स्मारयितुं कि यः अधर्मस्य पालनं करोति तस्य निमित्तं मृत्युदण्डः एव उचितः इति। अतः सम्पूर्णभारते 17 संस्कृतविश्वविद्यालयाः वर्तमाने सन्ति। विश्वविद्यालयेषु सर्वदा भिन्नभिन्नविभागाः भवन्ति। विभागेषु एकः विभागः अस्ति इतिहासपुराणानि इति। इतिहासे कः पाठ्यक्रमः? तु इतिहासे रामायणं महाभारतम् इति। द्वितीयः विभागः अस्ति धर्मशास्त्रम् इति। धर्मशास्त्रे किं पाठयन्ति? तु भारते 50-90 वर्षे नूतनं संविधानम् आगतं। तस्मात् पूर्वं यानि संविधानानि भारते आसन् तेषां सर्वेषां पाठनं धर्मशास्त्रविभागे भवति। तो ये उपलब्धाः सन्ति तेषां पाठनं, ये अनुपलब्धाः सन्ति तेषाम् अन्वेषणम् इति। भारतम् इति सनातनं राष्ट्रं, कदा तस्य उद्गमः जातः इति कोऽपि न जानाति, तस्य अन्तः कदा भविष्यति तदपि कोऽपि न जानाति। अतः
एतत् सनातनराष्ट्रम् इति एव प्रचलितम् अस्ति. यदारभ्य समाजः समूहरूपेण निवसति तदारभ्य काचित् व्यवस्था पालनीया भवति. व्यवस्था इत्युक्ते नियमाः, तेषां पालनेन एव समाजस्य रक्षणं भवति. यथा मार्गस्य सामान्यनियमः अस्ति, भारतदेशे वामतः गन्तव्यम्, अमेरिकादेशे दक्षिणतः गन्तव्यम् इति. सामान्यनियमस्य पालनं यदि कोऽपि न करोति तर्हि अपघातः भवति. विरुद्धदिशितः वाहनम् आगच्छति, घट्टनं भवति, तेन सः विद्यालयं वा मन्दिरं वा कार्यालयं गन्तुं यः इच्छति सः रुग्णालयं गच्छति. तेन तस्य विकासे बाधा उत्पन्ना भवति. सार्धैकमासं वा मासद्वयं तेन रुग्णालये भवितव्यं भवति अथवा शय्यायां भवितं भवति. तेन तस्य सर्वविधकार्याणि अवरुद्धानि भवन्ति. अतः विकासे बाधा उत्पन्ना भवति यदि नियमानां पालनं न कुर्वन्ति जनाः. अतः समाजे ये केऽपि निवसन्ति तेषाम् एतद् उत्तरदायित्वं नैतिकदृष्ट्या सामाजिकदृष्ट्या ये केऽपि नियमाः ज्येष्ठैः संविधाननिर्मातृभिः उपस्थापिताः तेषां पालनं सर्वैः करणीयं. तत्रैव सर्वेषां हितम् अस्ति, सर्वेषां यथा इच्छा तथा ते विकासं कर्तुं शक्नुवन्ति. अतः नियमपालनं समाजस्य हिताय अस्ति. तथैव सर्वदा नियमबद्धः समाजः एव विकासं करोति इति कारणेन भारते पूर्वारभ्य संविधानानि प्रतिकालं भिन्नभिन्नानि आसन्. तेषां विषये पारिभाषिकः शब्दः अस्ति स्मृतयः इति. स्मृतीनां निर्माणं भिन्नभिन्नकाले जातं, तेषां पाठ्यक्रमे संयोजनम् इति एव धर्मशास्त्रस्य पाठ्यक्रमः. तत्र भिन्नभिन्न संविधानानि एव पाठ्यन्ते. आधुनिकं संविधानं विधिशास्त्ररूपेण पृथक् पाठ्यते. तत्तु विधिविषयकाः महाविद्यालयाः पाठयन्ति. अतः धर्मशास्त्रविभागे संविधानानां पाठनम् अस्ति इति कारणेन पर्यायीशब्दः नियमानां निमित्तं संविधाननिमित्तम् अस्ति धर्मः इति. अतः धर्मशब्दस्य व्याख्या स्पष्टा अस्ति. आधुनिकरीत्या यत् विधिशास्त्रम् इति उच्यते तदेव धर्मः इति. अतः धर्ममार्गेण चलनीयम् एतस्य अर्थः नियमानुसारं चलनीयम् इति भवति. धर्मः त्रिप्रकारकः. एकः शाश्वतः धर्मः, अपरः युगानुकूलः धर्मः, तृतीयः अस्ति आपद्धर्मः इति. शाश्वतधर्मः इत्युक्ते ब्रह्माण्डस्य या रचना ईश्वरेण निर्मिता सा यथा नियमाः तथा चलति. सा व्यवस्था दृढा अस्ति, नियमिता अस्ति, शाश्वता अस्ति. तत्र परिवर्तनानि न भवन्ति इति कारणेन सर्वं सुव्यवस्थितं चलति. पृथ्वीतले अपि तस्यैव पालनं प्रकृतिः करोति. अतः मानवाः रक्षिताः सन्ति. अतः धर्मस्य पालनं सर्वे कुर्वन्ति, यथा ग्रहाः, भिन्नभिन्नग्रहाः. अनन्तरं ग्रहेषु ये या प्रकृतिः, सा प्रकृतिः इत्यादि सर्वे ब्रह्माण्डे ये केऽपि सन्ति ते सर्वे शाश्वतधर्मस्य पालनं कुर्वन्ति. पृथ्वी यथा भ्रमति, भिन्नभिन्नग्रहाः यथा भ्रमन्ति, तेषां भ्रमणम् एतावत् सुनिश्चितम् अस्ति इति कारणेनैव कदा
ग्रहणं भवति कदा मोक्षः भवति इति सर्वं सुविचारितं सुनिश्चितं भवति अतः सः शाश्वतः धर्मः इति युगानुकूलः धर्मः इत्युक्ते यथा कालः तथा धर्मस्य नियमाः परिवर्तिताः भवन्ति पुराकाले यदा भारतस्य उपरि आक्रमणानि आरब्धानि तदा भारतीयसंस्कृतेः प्रचारः अवरुद्धः जातः कारणम् अत्र एव राष्ट्रं युद्धे संलग्नितम् आसीत् अतः सम्पूर्णे पृथ्वीतले भ्रमणं कृत्वा स्वसंस्कृतेः प्रचारः करणीयः एतस्य निमित्तम् अवकाशः एव नासीत् अतः पूर्वम् अस्माकं पूर्वजाः सर्वदा विदेशेषु नौकाद्वारा व्यापारं कुर्वन्ति स्म भिन्नभिन्नग्रन्थानां द्वारा जनान् शिक्षयन्ति स्म अस्माकं संस्कृतेः प्रचारं कुर्वन्ति स्म तेन विश्वस्य कल्याणं जायमानम् आसीत् तत्र बाधा उत्पन्ना जाता परकीयानाम् आक्रमणकारणेन सम्पूर्णभारते युद्धस्थितिः आसीत् इति कारणेन नूतनः नियमः आगतः समुद्रोल्लङ्घनं न करणीयं कारणं ये स्वयं दुर्बलाः सन्ति ते अन्येभ्यः कथं वा शिक्षयितुं शक्नुवन्ति अतः एषः नूतनः नियमः कालसदृशः आसीत् यदा पुनः स्वातन्त्र्यं प्राप्तं स्वातन्त्र्यनिमित्तं युद्धं समाप्तं तदा पुनः सर्वे भारतीयाः सीमोल्लङ्घनं कुर्वन्ति स्म कुर्वन्ति इदानीं ते समुद्र उल्लङ्घनमपि कुर्वन्ति तत्र कोऽपि दोषः अस्ति इति न चिन्तयन्ति अतः कालः यथा तथा नियमाः द्वितीयम् उदाहरणमस्ति विवाहस्य उत्तरभारते महम्मदीयानाम् आक्रमणं तीव्रम् आसीत् इति कारणेन ते रात्रौ विवाहं कुर्वन्ति स्म कारणं तस्मिन् समये रात्रौ दीपाः न भवन्ति स्म बहु मन्ददीपाः भवन्ति स्म तु अन्धकारे विवाहः भवति इति कारणेन महिलानां सुरक्षा भवति स्म अन्यथा महम्मदीयाः भारतीयसुन्दरीमहिलान् महिलाः दृष्ट्वा नयन्ति स्म ते अपहरणं कुर्वन्ति स्म इति कारणेन रात्रिकाले विवाहः सम्पन्नाः भवन्ति स्म इदानीं तथा आवश्यकता नास्ति तथापि परिवर्तनं जायमानम् अस्ति किन्तु पूर्णं परिवर्तनं न जातं सः नियमः एतेन कारणेन आगतः कालानुसारं व्यवहारः करणीयः इति कारणेन आगतः अतः रात्रौ विवाहः भवन्ति स्म अतः युगानुकूलाः नियमाः इति द्वितीयः भागः आपद्धर्मः इति तृतीयः भागः आपद्धर्मस्य उदाहरणं यदि कश्चन गौ एकेन मार्गेण गच्छन्ती अस्ति तस्याः पृष्ठे कोऽपि गौहत्यां कर्तुं शस्त्रं स्वीकृत्य धावति अग्रे गौ पृष्ठे सः एकः मनुष्यः चतुष्पथे उपस्थितः अस्ति गौ तु एकेन दिशेन पलायति अनन्तरं यः गोहन्ता सः अपि आगच्छति मनुष्यं पश्यति कि गौ केन मार्गेण गता तदा तस्य पुरतः धर्मसङ्कटम् आगच्छति सः मनुष्यः चिन्तयति मया सत्यं वक्तव्यं वा असत्यं कारणं यदि सः सत्यं वदति तर्हि गौहत्या तस्य कारणेन जाता इति तस्य अपराधः यदि सः असत्यं वदति तर्हि असत्यम् उक्तवान् इति अपराधः अतः उभयत्रापि अपराधस्य सम्भावना इति कारणेन एकस्य चयनं तु करणीयमेव अतः सः आपद्धर्मस्य चयनं करोति अर्थात् असत्यं वदति महाभारतयुद्धे अपि
युधिष्ठिरेण आपद्धर्मस्य उपालनं कृतं नरो वा कुञ्जरो वा इति उक्त्वा तेन असत्यमेव उक्तं किन्तु धर्मस्य विजयः भवेत् इति कारणेन तथैव कृष्णेन सूचितम् आसीत् तथा तेन उक्तम् अतः आपद्धर्मः भिन्नः तु त्रिविधाः धर्माः पृथ्वीतले सन्ति पुनः धर्मस्य भिन्नभिन्नप्रकाराः अपि सन्ति यथा वयं भारते नगरेषु गच्छामः तर्हि धर्मशाला इति फलकं पश्यामः धर्मशालायां किं भवति तु तत्र प्रान्तस्थानां कृते निवासव्यवस्था भवति यदि सम्पन्ना धर्मशाला अस्ति तर्हि अन्नछत्रमपि भवति अतः सः प्रान्तस्थः न केवलं निवासं करोति तस्य बुभुक्षा अपि शान्ता भवति अग्रे सः स्वप्रवासार्थं गच्छति एषा व्यवस्था पुराकालतः चलति कारणं पूर्वं निवासार्थं होटेल् सदृशी रचना न आसीत् भाटकेन धनं स्वीकृत्य पान्थस्थानां व्यवस्था करणीया इति समाजः न चिन्तयति स्म तेषां सेवा करणीया इति धर्मः इति एव ते चिन्तयन्ति स्म अतः ये धनिकाः ते धर्मशालानां निर्माणं कृत्वा अन्नछत्राणां निर्माणं कृत्वा पुण्यप्राप्तिं कुर्वन्ति स्म ये साम्प्रतमपि महामार्गेण गच्छन्ति ते अपि फलकं पश्यन्ति धर्मकाटा इति तत्र तोलनं भवति लारी अथवा ट्रक् मध्ये यत्किमपि स्थापितं भवति तस्य तोलनं कर्तुं सः तत्र स्थानं भवति तत्र प्रामाणिकः व्यवसायः अस्ति तोलनं प्रामाणिकम् अस्ति तत्र ये प्रमाणपत्रं यच्छन्ति तत्र प्रामाणिकता अस्ति इति भावः धर्मकाटा इति फलके लिखित अन्तर्भूतः अस्ति अतः धर्म इति शब्दः तत्र योजितः अतः अत्र प्रामाणिकता इति शब्दः इति अर्थः पूर्वं सेवा इति अर्थः तथैव सेवायाः द्वितीयम् उदाहरणमस्ति धर्मार्थचिकित्सालयः इति धर्मार्थचिकित्सालये केवलम् अल्पपञ्जीयनमूल्यं स्वीकृत्य तस्य उपचारः भवति यः कोऽपि तत्र गच्छति तस्य अतः धर्म इति शब्दः किमर्थं तु सेवा इति अर्थः तत्र भवति परिवारेषु भिन्नभिन्नप्रकारेण जनाः निवसन्ति केचन पितामहा इति उक्ताः केचन पिता इति सम्बोधनेन आहूताः केचन पुत्रादयः भवन्ति अतः पुत्रस्य कार्यं किं तु ये गृहे ज्येष्ठाः तेषां सेवा करणीया ये अनुजाः तेषां पालनं करणीयम् इति यः मध्यमवर्गीयः मुख्यपुरुषः भवति तस्य उत्तरदायित्वं भवति अतः तस्य पुत्रधर्मः अपि अस्ति पितृधर्मः अपि अस्ति तस्य पत्नी अस्ति तस्याः पतिधर्मः पत्नी क्षम्यतां पत्नीधर्मः अपि अस्ति अतः श्वशुरस्य श्वश्रोः च सेवा करणीया इति तस्याः धर्मः अतः कर्तव्यम् इति अर्थः पुत्रधर्मस्य पालनं करणीयम् इति मम कर्तव्यम् अतः एषः धर्मः अपि पालनीयः अतः धर्मस्य विविधानि रूपाणि सन्ति किन्तु धर्ममार्गेण चलनीयम् इति आग्रहः अनादिकालतः अस्ति महाभारते प्रसङ्गः आगच्छति तत्र यक्षप्रश्नः इति कश्चन महाभारते भागः पाण्डवाः यदा वने विचरन्ति स्म तदा पिपासिताः अभवन्
तदा कनिष्ठपु भ्रातरं सर्वे प्रेषितवन्तः जलम् अन्वेषयतु आनयतु च. सः वने इतस्ततः भ्रमणं कृतवान्. तदा तेन तडागः दृष्टः. तडागतः पात्रे जलं स्वीकर्तुं यदा सः उद्युतः जातः तदा यक्षस्य ध्वनिः तेन श्रुतः. यक्षः सरोवरस्य रक्षणं कर्तुम् एव तत्र उपस्थितः आसीत्. तेन उक्तं विनाम् अनुमतिं भवान् कथं जलं स्वीकरोति? आदौ मम प्रश्नानाम् उत्तराणि वदतु, तदा एव भवतः जलं नेतुम् अधिकारः भविष्यति. अतः तेन प्रश्नाः पृष्टाः. तेषाम् उत्तराणि दातुं यः नकुलः सः न शक्तवान्. अनन्तरम् इतोपि सः न आगतः इति कारणेन तस्य अन्वेषणार्थं द्वितीयः, तृतीयः, चतुर्थः, पञ्चपाण्डवेषु चत्वारः गताः. क्रमेण ते सर्वे प्रश्नानाम् उत्तराणि दातुं न शक्तवन्तः इति कारणेन तेषां मूर्तिमध्ये परिवर्तितं जातं. ते मूर्तयः जाताः. अन्ते युधिष्ठिरः गतवान्. यक्षेण तमपि आवाहनं कृत्वा प्रश्नाः पृष्टाः. युधिष्ठिरेण सम्यक् उत्तराणि प्रदत्तानि. तत्र एकः प्रश्नः आसीत्, धर्मः इत्युक्ते किम्? कारणं युधिष्ठिरः स्वयं धर्मराजः इति सम्बोधनेन आहूतः भवति स्म. अतः एषः स्वाभाविकः प्रश्नः. अतः यक्षेन पृष्टं धर्मः इत्युक्ते किम्? तदा धर्मराजेण उक्तम्, एतस्य विषये श्रुतिपुराण इत्यादिषु अपि समानं मतं नास्ति. यथा तेन श्रुतिर्विभिन्ना स्मृतयो विभिन्ना, नैको मुनिर्यस्य मतं प्रमाणम् इति उक्तम्. अतः किं करणीयं? कस्यापि एकमतं नास्ति धर्मः कः इति. अतः अहं कथं व्याख्यां करोमि? अतः अग्रे तेन उक्तं, धर्मस्य तत्त्वं निहितं गुहायां, महाजनो येन गतस्य पन्था. अतः धर्मस्य तत्त्वं बहु गुह्यम् अस्ति. तस्य व्याख्यानं कर्तुं काठिन्यं वर्तते. यथा मीमांसाशास्त्रे प्रथमं सूत्रम् अस्ति, अथातो धर्मजिज्ञासा. धर्मस्य जिज्ञासा करणीया, किमर्थं करणीया इत्यादि अग्रे सूत्राणि सन्ति. अतः धर्मविषये बहूनां भिन्नं भिन्नं मतम् अस्ति इति कारणेन अन्ततः युधिष्ठिरेण उक्तं, महाजनो येन गतस्य पन्थः. इत्युक्ते महापुरुषाः ये अस्माकं पूर्वजाः, येषां जीवनम् आदर्शवदस्ति, ते यथा आचरितवन्तः तथा अस्माभिः आचरणीयम्, एषः एव धर्ममार्गः इति. अतः धर्मस्य विषये केवलं चर्चाम् अकृत्वा महापुरुषाणाम् अनुकरणं करणीयम् इति तेन उत्तरे उक्तम्. तेन यक्षः सन्तुष्टः जातः. सर्वे भ्रातरः अपि जीविताः अभवन्. सर्वे पाण्डवाः पिपासवः सर्वे जलं प्राप्तवन्तः इति कथा. अतः सर्वैः धर्ममार्गेण गन्तव्यम्. एतस्य अर्थः महापुरुषाणाम् अनुकसरणं करणीयम्. तेन किं भवति? तु यदि धर्मस्य आचरणं कुर्वन्ति तदा समाजस्य रक्षणं भवति. समाजस्य रक्षणं भवति चेत् आत्मानं रक्षणमपि भवति. अतः सूक्तिः अस्ति, धर्मो रक्षति रक्षितः. यः धर्मस्य रक्षणं करोति तस्य रक्षणं स्वयमेव भवति. अतः सर्वैः जनैः धर्ममार्गेण गन्तव्यं. धर्मस्य तत्त्वं
गुह्यम् अस्ति इति कारणेन महापुरुषाणां जीवनं स्मृत्वा तेषाम् आदर्शं पुरतः उपस्थाय तेन मार्गेण गन्तुं प्रयत्नः करणीयः, तदा एव धर्माचरणं जातम् इति वक्तुं शक्यते। इतोपि धर्मस्य लक्षणानि मनुस्मृतौ लिखितानि सन्ति। धृतिक्षमादमस्तेयं शौचम् इन्द्रियनिग्रहः, धीर्विद्या सत्यमक्रोधो दशमं धर्मलक्षणम् इति। अतः तत्र दशलक्षणानि उक्तानि। धृति इत्युक्ते धैर्यं, क्षमा इत्युक्ते क्षमा करणीया इति सर्वे जानन्ति, दमः इत्युक्ते अस्माकम् इन्द्रियाणां बहिर्मुखता अस्ति, तस्य परिवर्तनं कृत्वा अन्तर्मुखी भवेयुः इन्द्रियाणि इति प्रयत्नः। अस्तेयम् इति अचौर्यं तस्य अर्थः। धृतिक्षमादमस्तेयं शौचम् इत्युक्ते स्वच्छता। इन्द्रियनिग्रहः, दश इन्द्रियाणि सन्ति, पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि इति, तेषाम् उपरि संयमः इति तस्य अर्थः। धीः इत्युक्ते बुद्धिः, विद्या इत्युक्ते सा विद्या या विमुक्तये, या विद्या मुक्तिं ददाति सा एव विद्या, अन्याः सर्वाः अविद्याः सन्ति। अतः विद्या पठनी प्राप्तव्या, पठनीया। धीर्विद्या सत्यम् अक्रोधः, सत्यवचनं सर्वदा वक्तव्यं, कदापि क्रोधः न करणीयः। कारणं क्रोधस्य विषये गीतायां स्पष्टम् उक्तमस्ति, यः क्रोधं करोति तस्य सर्वं नश्यते, अतः क्रोधः न करणीयः। क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् विनश्यति इति। अतः धीः विद्या सत्यमक्रोधो दशमं धर्मलक्षणम्। अतः दशलक्षणानि धर्मस्य सन्ति, तेषां पालनम् एतस्य अर्थः, धर्ममार्गेण गन्तव्यम् इति अपि स्पष्टम् अस्ति। सर्वोच्चन्यायालयस्य पृष्ठभागे यत्र मुख्यन्यायाधीशः उपविशति तस्य पृष्ठभागे लिखितमस्ति धर्मो रक्षति रक्षितः इति। अतः सर्वोच्चन्यायालयस्य भारते आदर्शवाक्यमस्ति धर्मस्य रक्षणं करणीयम् इति। बेङ्गलूरे नेशनल् ला स्कूल् इति कालेज् अस्ति, महाविद्यालयः अस्ति, विश्वविद्यालयः अस्ति, तस्यापि बोधवाक्यम् आदर्शवाक्यम् एतदेव अस्ति, धर्मो रक्षति रक्षितः। अतः सर्वैः धर्मस्य पालनं करणीयम् इति अपेक्षा सर्वोच्चन्यायालयतः सर्वे कुर्वन्तः सन्ति। विवेकानन्दः इति यूनाम् आदर्शः भारते विद्यते, अतः तेनापि स्वभाषणे धर्मस्य पालनं करणीयम् इति आग्रहेण उक्तम्। तस्य कथनमासीत्, भारतीयराष्ट्रम् इति सनातनराष्ट्रं, विश्वे सर्वेषां राष्ट्राणाम् उदयः हेतुना भवति, अतः भारतस्य उदयस्य हेतुः अस्ति धर्मस्य रक्षणम्। अतः भारतस्य मूलविषयः अस्ति धर्मः। यथा यूरोपियन् देशेषु इङ्ग्लेण्ड् देशस्य धर्मः अस्ति व्यापारः, तेषां रक्ते एव व्यापारः अस्ति, तेषां मूलतत्त्वम् अस्ति धनार्जनं, तथैव भारतीयानां रक्ते
अस्ति धर्मः, धर्मस्य पालनं कर्तुं ते सदैव तत्पराः भवेयुः इति अपेक्षा विवेकानन्देन अपि कृता। अतः सम्पूर्णभारतस्य केन्द्रम् अस्ति धर्मः, तस्य अर्थः अवगन्तव्यः तथा आचरणं करणीयम् इति एव भारतस्य उत्कर्षाय कारणं भविष्यति इति अलम्। धन्यवादः, नमो नमः। आशास्महे यत् अद्यतनभाषणस्य विषयः सर्वेभ्यः प्रेरणादायकः इति। सनातनधर्मस्य वैशिष्ट्यं, तस्य लक्षणानि च अस्माभिः अवगन्तव्यानि, अग्रे सारणीयानि च। धर्मो रक्षति रक्षितः इति सूक्तेः मुख्यत्वे अपि नास्ति संशयः। अस्मिन् विषये श्रीशमहोदयः उत्तमरीत्या अस्मान् बोधितवान् इति महते सन्तोषाय महोदयाय हार्दं कार्तज्ञं निवेदयामि। सर्वेभ्यः दर्शकेभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण एतं कार्यक्रमं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। ॐ हरिः ॐ श्री गुरुभ्यो नमः।